फोर्त् दशकं कल्यतां मम कुरुष्व तावतीं कल्यते भवतुपासनं यया स्पष्टमष्टविध योगचर्यया पुष्टया आशु तव तुष्टिमाप्नुयाम् ब्रह्मचर्य दृढताधिभिः यमैः आप्लवादि नियमैश्च पाविताः कुर्महे दृढम् अमी सुखासनं पङ्कजाद्यम् अपि वा भवत्पराः तारम् अन्तः अनुचिन्तसन्ततं प्राणवायुम् अभियम्य निर्मलाः इन्द्रियाणि विषयात् अथापहृत्य आस्महे भवत् उपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतो धारयेम धिषणा मुहुर्मुहुः तेन भक्तिरसम् अन्तरार्द्रताम् उद्वहेम भवत् अङ्घ्रिचिन्तकाः विस्फुटा अवयवभेदसुन्दरं त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिम् ईदृशीम् उन्मिषत् मधुरताहृतात्मनां सान्द्रमोदरस रूपमान्तरं ब्रह्मरूपम् अयिते अवभासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिम् अयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणाधिकम् इत्थमभ्यसननिर्भरोल्लसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सञ्चरेम शुक नारदातिवत् त्वत्समाधिविजयेतु यः पुनः मङ्क्षुमोक्षरसिकः क्रमेण वा योगवश्यम् अनिलं षडाश्रयैः उन्नयति अज सुषुम्नया शनैः लिङ्गदेहमपि सत्यजन् अथो लीयते त्वयि परे निराग्रहः ऊर्ध्वं खलु कुतुकीतुमूर्धतः सार्धमेव करुणैः निरीयते अग्निवासरवलक्षपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितो अथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेधसः पदम् अतः पुरैव वा तत्र वा तव पदेऽथवा वसा प्राकृतप्रलययेति मुक्ततां स्वेच्छया खलु पुरापि मुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महोनिलद्यो महत् प्रकृतिसप्तकावृतिः तत्तदात्मकतया विशंसुखी याति ते पदपनावृतं विभो अर्चिराति गरिमीदृशीं व्रज विच्युतिं न भजते जगत्पते सच्चिदात्मक भवत् गुणोदयान् उच्चरन्तं
अनिलेश पाहि माम्। फिफ्त् दशकं। व्यक्ताव्यक्तमिदं न किञ्चिदभवत् प्राक् प्राकृतप्रक्षये मायायां गुणसाम्य वृद्धविकृतौ त्वयि आगतायां लयं नो मृत्युश्च तदा अमृतं च समभूत् न अह्नो न रात्रेः स्थितिः तत्र एकस्त्वम् अशिष्यथाः किल परानन्द प्रकाशात्मना कालः कर्मगुणाश्च जीवनिवः विश्वं न कार्यं विभो चिल्लीलारतिं येयुषि त्वयि तदा निर्लीनताम् आययुः तेषां न एव वदन्ति असत्त्वम् अयि भो शक्त्यात्मना तिष्ठतां नो चेत् किं गगनप्रसूतसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्धकालविगतौ ईक्षां शिशिक्षात्मिकां बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिः अखिलादृष्टं स्वभावो अपि च प्रादुर्भूय गुणान् विकासविदधुः तस्याः सहायक्रिया माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैः तां प्रतिबिम्बतो विविशिवान् जीवोऽपि न एवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वम् असृजत् यो असौ महान् उच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु निर्विकल्पम् अहम् इति उद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्प बोधकमहं तत्त्वं महान् खलु असौ सम्पुष्टं त्रिगुणैः तमो अतिबहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात् त्रिविधात्मसाध्य वैकारिको भूयः तैजसतामसौ इति भवान् आद्येन सत्त्वात्मना देवेन इन्द्रियमानिनो कृत दिशावातार्कपाश्याश्विनो वह्नीन्द्राच्युत मित्रकान् विधुविधि श्रीरुद्रशारीरिकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यान्वितं तश्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणः तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दात् व्योमततः ससर्जित विभो स्पर्शं ततो मारुतं तस्मात् रूपमतो महो अथ च रसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनात् आद्याध्यधर्मान्वितं भूतग्रामम् इमं त्वमेव भगवन् प्राकाशयः तामसात् ये ते भूतग्राममूर्तयः
भूतगणाः तथेन्द्रियगणा देवाश्च जाताः पृथक् नो शेकुर्भुवनाण्ड निर्मितविधौ देवैरमीभिस्तदा त्वं नानाविध सूक्तिभिः नुतगुणः तत्त्वानि अमूनि आविश चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डं व्यधाः अण्डं तत्खलु पूर्वसृष्टसलिले अतिष्ठत् सहस्रं समाः निर्भिन्दन् अकृथाः चतुर्दश जगत् रूपं विराडाह्वयम् साहस्रैः करपादमूर्धनिवहैः निःशेषजीवात्मको निर्भातो असि मरुत्पुराधिपसमां त्रायस्व सर्वामयात्।